हरिः ओम। श्री सरस्वती द्वादशनामस्तोत्रम्। सरस्वती त्वीयं दृष्ट्वा वीणापुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम। प्रथमं भारती नाम, द्वितीयं च सरस्वती, तृतीयं शारदा देवी, चतुर्थं हंसवाहना, पंचमं जगति ख्यातं, षष्ठं वागीश्वरी तथा कौमारी, सप्तमं प्रोक्तामष्टमं ब्रह्मचारिणी, नवमं बुद्धिदात्री च दशमं वरदायिनी, एकादशं क्षुद्रघण्टा, द्वादशं भुवनेश्वरी, ब्रह्मी द्वादशनामानि त्रिसन्ध्यं यः पठेत् नरः सर्वसिद्धिकरी तस्य प्रसन्न परमेश्वरी। सा मे वसतु जिह्वाग्रे ब्रह्मरूपा सरस्वती। हरिः ओम। इति श्री सरस्वती द्वादशनामस्तोत्रं सम्पूर्णम्।